सर्वेभ्यो नमस्कारः। अस्माकं वेद संस्कृत समिति इति अस्माकं संस्थायाः कार्यक्रमे सर्वेषां प्रति हार्दिकं स्वागतं व्याहरामि। आगच्छन्तु। प्रप्रथमम् अहं वन्दे मातरं गायामि। तदनन्तरं वेद आरम्भश्लोकानां पठनं, प्रार्थनाश्लोकानां पठनं भविष्यति। अस्तु, धन्यवादः। प्रप्रथमम् अहं वन्दे मातरं गायामि। वन्दे मातरम्, वन्दे मातरम्, सुजला सुफला मलयज शीतला सस्यश्यामला मातरम् वन्दे मातरम्। शुभ्रज्योत्स्ना पुलकितयामिनी उल्लकुसुमित द्रुमदलशोभिनी सुहासिनी सुमधुरभाषिणी सुखदां वरदा मातरम् वन्दे मातरम् वन्दे मातरम्। धन्यवादः। इदानीम् अस्माकं समूहे एकः बालकः उपस्थितः अस्ति। तस्य नाम भूमिक् इति। सः केन्द्रीयविद्यालये बेगंपेट भाग्यनगर प्रान्ते स्थित केन्द्रीयविद्यालये पठति। सः सम्यक्तया गुरुमुखतया नमकं चमकं किञ्चित् वेदम् अपि अधीतवान्। अतः एव तम् अहम् अत्र आह्वानं दत्तवान्। इदानीं महोदय अस्माकं वेद प्रार्थना श्लोकान् पठति। अस्तु, भूमिक् महोदय कृपया। आं महोदय। गणानां त्वा इत्यादि श्लोकपठनम् आरम्भं करोतु। धन्यवादः। मम नाम भूमिकः। मम श्लोकाः पठामि। पठामः। ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पत आनः शृण्वन्नोतिभिः सीदसादनम् महागणाधिपतये नमः। ॐ प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु। ॐ श्री महासरस्वत्यै नमः। ज्ञानानन्दमयं देवं निर्मलास्फुटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे।
श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम् स्माकारं शङ्कराचार्यं केशवं भद्रालयम् श्रुतभाष्यकर्तृ वन्दे भगवन्तु पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभाग अस्तु। अत्र अन्तर्जालक्लेशः अस्ति इत्यहं मन्ये। अहमेव अवशिष्टानि श्लोकानि पठामि। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। असतो मा सद्गमय तमसो मा ज्योतिर्गमय मृत्योर्मा अमृतं गमय। ॐ शान्ति शान्ति शान्तिः। मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। अस्तु, धन्यवादः। इदानीमहम् अस्माकं गुरुवर्यः ब्रह्मश्री नरेन्द्र काप्रे वर्यं प्रार्थयामि। महोदय आगच्छन्तु, अस्माकं प्रवचनं ज्ञानदानं च प्रारम्भं करोतु इति चरणस्पर्शं कृत्वा प्रार्थयामि। हरि ओम्। श्रूयते वा? आं श्रूयते महोदय। आरम्भं करोमि तर्हि। धर्मदृढस्तब्धमूलः वेदस्कन्धः पुराणशाखाढ्यः क्रतुकुसुमः मोक्षफलः मधुसूदनपादपो जयति। नमस्सर्वेभ्यः। वेदसंस्कृति समिति द्वारा
प्रति सप्ताहान्ते समायोजितं भवति संस्कृतचिन्तनसत्रम्। तस्य अद्यतनभागे क्रमागतस्य सदाचारस्वरूपस्य चिन्तनम् अवश्यं वयं कुर्मः। तत्पूर्वं किञ्चित् प्रासङ्गिकम्। इदानीं देशे सर्वत्र ग्रीष्मतापः तथैव वैशाखमासस्य कृष्णः पक्षः अग्रिमे सप्ताहे अनेके विशेषाः यथा आवर्षं भवन्ति तथा भवन्त्येव। अद्य अहं भारतात् बहिः दूरे देशे ब्राज़ील् इति नाम्ना प्रसिद्धे देशे अस्य देशस्य राजधानी नगरमस्ति ब्राज़ीलिया। अस्मिन् नगरे अस्मि। कश्चन महात्मा स्वामी तिलकः इति प्रायः 60 वर्षेभ्यः पूर्वं भारतीय अध्यात्ममार्गस्य प्रचाराय बहुषु देशेषु अटनं कृत्वा तत्रत्यान् जनान् मार्गं दर्शितवान्, बोधितवान् च। सः महात्मा अस्मिन् देशे अस्मिन् नगरे बहून् जनान् सन्मार्गं, वैदिकमार्गम्, अध्यात्ममार्गं दर्शितवान्। तेन सन्तुष्टाः, सानन्दाः। तस्य शिष्यभावं स्वीकृतवन्तः नैके जनाः नित्यं साधनां कर्तुम् एकं स्थानम् अत्र निर्मितवन्तः। यत् स्थानं ज्ञानमन्दिरम् इति नाम्ना ब्राज़ील् देशे अस्ति। अस्य ज्ञानमन्दिरस्य स्थापना 50 वर्षेभ्यः पूर्वम् अस्मिन्नेव सप्ताहे आसीत्। ततश्च स्वामी तिलकमहोदयस्य देहत्यागः अपि अस्मिन्नेव पक्षे आसीत्। अतः अस्य आश्रमस्य 50तमवर्षारम्भ महोत्सवः स्वामीचरणानां ब्रह्मीभूतस्य 40 वर्षाणि यातानि। तदनु तेषाम् अर्चनं, श्रद्धाञ्जलिसमर्पणम् एतत् सर्वम् अत्रत्याः आयोजितवन्तः। तस्मिन् आयोजने नैके विशिष्टाः भारतदेशात् अत्र समागताः सन्ति। तेषु प्रथमतया नर्मदायाः तीरे वैदिकविद्यापीठम् इति नाम्ना प्रसिद्धमेकं वेदाध्ययनकेन्द्रं, तस्य केन्द्रस्य सञ्चालकाः, संस्थापकाः श्रीमन्तः निरञ्जनशर्मा महोदयाः अत्र आगताः सन्ति। तेषां सह तैः सह त्रयः अन्ये स्वामीचरणानाम् अनुयायिनः, येषु श्रीमान् अमित चतुर्वेदी इति देहलीतः, राजीव महोदयः योगाचार्यः भोपालतः, ततश्च
मम समीपे उपविष्टः एषः श्रीमान् पङ्कजमीणा महोदयः वैयाकरणः। एते चत्वारः ततः आगताः। चत्वारः अमेरिकादेशतः अस्य महोत्सवस्य कार्यक्रमेषु भागं वोढुम् आगतवन्तः। आवां द्वौ भाग्यनगरतः एवं 10 जनाः भारतीयाः इदानीम् अस्तु। तत् आदौ अहम् अत्र किञ्चित् दर्शयितुम् इच्छामि। इदं क्षेत्रं ज्ञानमन्दिरमिति। अत्र दक्षिणे पार्श्वे येषां चित्रं दृश्यते ते बजरङ्गदासमहोदयाः महात्मानः। ततश्च प्रभु श्रीरामस्य आञ्जनेयस्य राधाकृष्णयोः एवं चित्राणि दृश्यन्ते। इदमेव ज्ञानमन्दिरमिति। अद्य 10:00 अत्र नैके कार्यक्रमाः भविष्यन्ति। गत प्रायः 3 सप्ताहेभ्यः अत्र विशिष्टाः कार्यक्रमाः जायमानाः सन्ति। भारतदेशस्य राजदूतः यः अस्मिन् देशे कार्यं करोति सः भाग्यनगरस्थः एव कश्चन सोऽपि गतसायम् अत्र उपस्थितः आसीत्। श्वः भारतीयदूतावासकार्यालये ते अस्मान् आहूतवन्तः। तत्रापि वयं गमिष्यामः। अत्यन्तं सुन्दरोऽयं देशः, सुन्दरोऽयं प्रान्तः। अत्र बहिः यज्ञशाला वर्तते, उत्तमाः वृक्षाः सन्ति, पुष्पाणि सन्ति, निवासार्थमपि भवनानि सन्ति। एवं भारतीयाः कथं विश्वे सर्वत्र अध्यात्ममार्गस्य दीपं प्रज्वाल्य दर्शनं कारयन्ति इति न केवलम् इदानीं काले अपि तु युगान्तरेभ्यः आरभ्य इयं परम्परा प्रवर्तमाना अस्ति। तत्र येषाम् अनुग्रहेण इदं क्षेत्रं निर्मितं स्वामी तिलकाः इति, तेषां चित्रम् अत्र पश्यन्तु। एते एव स्वामी तिलकाः इति। अत्यन्तं सदाचारसम्पन्नः, त्यागधनाः, परमविरक्तः एषः महानुभावः, महाप्रज्ञाशाली, बहुभाषां जानाति स्म। बहुषु भाषासु ग्रन्थान् रचितवान्, व्याख्यानानि कृतवान्, असङ्ख्यातान् शिष्यान् सन्मार्गं दर्शितवान्। अस्य महोदयस्य कार्यप्रभावः इदं ज्ञानमन्दिरम्। अस्तु, अस्मिन् ज्ञानमन्दिरे इदानीम् अहमस्मि। पुनः आगामिनि भानुवासरे अपि अहम् अत्रैव भवामि। ततः परम् इतः मम प्रवासः अमेरिकादेशे भविष्यति। ततः अपि यथा सौकर्यं वयम् अस्माकं भानुवासरीयं सदाचारस्वरूपचिन्तनं साधयामः। एतावत् प्रास्ताविकं कृत्वा
इदानीमहम् आरम्भे मम पार्श्वे उपविष्टः यः वैयाकरणः अस्ति, युवकः श्रीमान् पङ्कजः, तम् अनुरुन्धे कृपया 5 वा 10 निमेष पर्यन्तं व्याकरणस्य विषये किञ्चित् बोधयतु। स्वागतम्। नास्ति किं वक्तुं यद् भवान् वक्तुम् इच्छति। अस्तु तर्हि अस्तु। एषः युवकः वैदिकविद्यापीठे व्याकरणस्य अध्यापकरूपेण कार्यं कुर्वन् अस्ति। वयं सर्वे जानीमः, संस्कृतक्षेत्रे इदानीं सुप्रसिद्धा विदुषी श्रीमती पुष्पा दीक्षितवर्या, तस्याः अन्तेवासी एषः। तत्र अनेन व्याकरणम् अधीतम्। इदानीं सः वक्तुं किञ्चित् किं वदामः, असामर्थ्यमिति न, किञ्च असमयम् इति उक्त्वा अग्रे कदाचित् अहम् अस्मिन् उपक्रमे भवामि इति वदति। अतः तस्मै अस्माकं सर्वेषां पक्षतः अहं धन्यवादान् उक्त्वा इदानीं वयम् अस्माकं यत् सदाचारस्वरूपं यत् प्रकृतं तस्मिन् विषये आरम्भं करोमि। गतसप्ताहे सायं सन्ध्याविषयः अस्माभिः चिन्तितः। सायं सन्ध्यावन्दनं बहिर्जले इति कश्चन विशेषः। स च सदाचारः प्रायः यत्र विप्रोत्तमाः वसन्ति, धर्मम् आचरन्ति, तेषां जीवने दृश्यते। अपि च सायं सन्ध्यावन्दनात् परं किं कर्तव्यम्, अग्रे आचारः कथं स्यात्, तद्विषये अद्य चिन्तनं कुर्मः। तत्र सायं सन्ध्यावन्दनम् उपास्य अनन्तरं गृहागमनसमये, प्रत्यागमनसमये देवतानां दर्शनं कृत्वा गृहं प्रविशेयुः। तदनन्तरं विशेष्य ब्रह्मचारिणां कृते अत्र धर्मस्य आचारस्य बोधं कुर्वन्ति। ब्रह्मचारी तु अग्निकार्यं कुर्यात्। यः आहिताग्निः सः अग्निहोत्रं करोति सायं सन्ध्यावन्दनोत्तरं विहारे। यः औपासनाग्निवान् साग्निकः सः सायं सन्ध्यावन्दनात् परम् औपासनं करोति। यश्च ब्रह्मचारी सः अग्निकार्यं कुर्यात्। तत्र सायं प्रातः समिधमादध्यात् इति आचार्यस्य आश्वलायनस्य गृह्यसूत्रेषु उपनयनप्रकरणे वचनम्। तथैव अग्निं कार्यं ततः कुर्यात् सन्ध्ययोरुभयोरपि इति वचनमपि प्रसिद्धमस्ति इति। तत्र अन्यः कश्चन विशेषः, सायमेव वा अग्निकार्यं, केवलं सायङ्काले एव अग्निकार्यं भवितुमर्हति। एवं लौगाक्षेः वचनं। लौगाक्षिः इति कश्चन स्मृतिकारः ऋषिः। सायमेवाग्निमिन्धीत इति तस्य वचनं। तच्च अग्निकार्यं मेधाजननपर्यन्तम् उपनयनाग्नौ, तदुत्तरं लौकिकाग्नौ। तत्र
उपनयनात् परं चतुर्थे हनि मेधाजननम् इति कश्चन संस्कारविशेषः उक्तः अस्ति। तस्मिन् मेधाजनने ब्रह्मचारी उपनयनप्रभृति दीक्षाम् आचरति। उपनयनसमये दीक्षा रूपेण वस्त्रम्, उपवस्त्रं, मेखला, दण्डम्, अजिनम् एतत् सर्वं यत् स्वीकरोति तैः सह ग्रामात् बहिः गत्वा उपनयनप्रभृति चतुर्थे दिवसे पलाशवृक्षसन्निधौ गन्तव्यम्। पलाशवृक्षः ब्रह्मवृक्षः इति शास्त्रेषु प्रसिद्धः। तत्र विद्यते काचन कथा, प्रसङ्गः। तं प्रसङ्गमपि वदामि। पलाशवृक्षस्य सुश्रवाः इति एकं नामापि प्रसिद्धमस्ति। पलाशवृक्षः ब्रह्मवर्चसकामः तेजस्कामः यः भवति तस्य अत्यन्तं लाभाय भवति। पालाशंयोपं कुर्वीत तेजस्कामो ब्रह्मवर्चसकामः इति वेदेषु निर्दिष्टमस्ति। ब्रह्मचारी तेजः इच्छति, ब्रह्मवर्चसमपि इच्छति। अतः सः पलाशवृक्षस्य पूजनं कुर्यात्, अर्चनं कुर्यात् इति कश्चन विशेषः। तत्र पलाशवृक्षस्य अनुग्रहेण सः मेधां प्राप्नोति। यया मेधया सः वेदं पठितुं, वेदं ग्रहीतुं, वेदं सम्यक् अवधारणं कर्तुं समर्थो भवति। तत्र ब्रह्मचारी पलाशवृक्षस्य पूजनं कृत्वा हस्ते उदकुम्भं स्वीकृत्य पलाशवृक्षस्य प्रदक्षिणां करोति, नमस्करोति च। एवं त्रिवारं कर्तव्यम्। प्रत्यावृत्तिः कश्चन मन्त्रः पठ्यते। सुश्रवः सुश्रवा असि यथा त्वं सुश्रवः सुश्रवा असि एवं मां सुश्रवः सौश्रवसं कुरु। यथा त्वं देवानां यज्ञस्य निधिपोऽसि एवम् अहं मनुष्याणां वेदस्य निधिपो भूयासम् इति मन्त्रः। संग्रहेण अस्य मन्त्रस्य तात्पर्यं, हे सुश्रवाः, यथा त्वं देवानां यः निधिः यज्ञः तस्य यज्ञरूपस्य देवनिधेः गोप्तासि, तथा तवानुग्रहेण अहं मनुष्याणां यः निधिः वेदः तेषां वेदानां गोप्ता भवामि इति मंत्रस्य तात्पर्यम्। यतोहि भवान् सुश्रवाः असि, नाम बहुश्रवणं कृतवान्। तत्र कथा। सृष्ट्यादौ यदा भगवतः श्रीमन्नारायणस्य अनुग्रहेण सृष्टिकर्ता प्रजापतिः स्वहृदये सर्वान् वेदान् प्रादुर्भूतान् इति ज्ञातवान्। ततः परं मम कार्यं किम् इति पृष्टे सति सः जगद्गुरुः श्रीमन्नारायणः आदिशति विश्वं सृज इति।
सर्वस्यापि विश्वस्य निर्माणं कुरु इति। तदानीं कुत्रापि किमपि न दृश्यते। विश्वोत्पत्तेः प्रागियं स्थितिः। तर्हि विश्वं नाम किं, तस्य स्वरूपं किं, तस्य निर्माणमार्थं कथं करवाणि, कृपया अनुगृह्णातु भवान् इति तेन प्रार्थिते सति सः जगद्गुरुः श्रीमन्नारायणः आदिशति, अरे हे वेदगर्भ, तव हृदये वेदाः प्रकाशिताः सन्ति खलु, तेषां वेदानां सम्यक् अनुष्ठानं जपम् अभ्यासं कुरु, ते वेदाः एव तव सर्वम् उपदिशन्ति बोधयन्ति। वेदशब्देभ्यः सृष्टेः निर्माणं कुरु। अस्तु, अहं वेदानाम् अभ्यासं करोमि, किञ्च मम वेदाभ्यासः सदोषः अस्ति उत दोषपूर्णः, अस्य कथं निर्णयः, कः तस्य साक्षी श्रोता भवेत्। तदानीं सः जगद्गुरुः पालाशं निर्मीय अस्य वृक्षस्य अधः उपविश्य भवान् वेदाभ्यासं करोतु। यदि भवतः पाठः उत्तमः भवति तर्हि एषः वृक्षः प्रसन्नः सन् सुपुष्पितः भवति, पत्रैः पूर्णः भवति। यदि भवान् दोषपूर्णं स्खलनं करोति वेदपाठे, तर्हि तव एकस्य स्खलनस्य सूचकम् एकं पत्रम् अधः पतति। एवं प्रकारेण व्यवस्थां कृत्वा इदानीं भवान् आरम्भं करोतु इति प्रजापतिम् उपदिश्य सः जगद्गुरुः अन्तर्हितः अभवत्। तदा सः प्रजापतिः अस्य पलाशवृक्षस्य अधः उपविश्य वेदानाम् अभ्यासम् आरब्धवान्। अग्निमीळे पुरोहितम् इषेत्वोर्जेत्वा शन्नो देवीर्विष्टये अग्नायाहि वीतये इत्यादि वाक्यैः। तदा अकस्मात् सर्वोऽपि वृक्षः निष्पत्रो जातः, सर्वाणि वृक्षपत्राणि अधः पतितानि, एकमपि पत्रं वृक्षस्य उपरि न आसीत्। अत्यन्तं भीतः प्रजापतिः, किं मम अध्ययनस्य आरम्भे एव यदि सर्वाणि पत्राणि पतितानि तर्हि अस्य अर्थः अहम् असमर्थः, अयोग्यः, मम पाठः अपि अशुद्धः, दोषपूर्णः, कुतः एवं जायते इति भीतः सन् सः रोदनम् आरब्धवान्। तदा भगवन्तं प्रार्थयते, माम् अनुगृह्णातु, एतत् सर्वं किं जायमानमस्ति इति अहं किमपि ज्ञातुम् अशक्तः, भवान् एव मार्गं दर्शयतु। तदानीं सः जगद्गुरुः नारायणः पुनः तत्र तं पृच्छति, भवान् कथम् आरम्भं कृतवान् तद् एकवारं मां वदतु। अग्निमेळे पुरोहितम् एवं ऋचां पाठः मया कृतः, इषेत्वोर्जेत्वा इतः मया यजुर्वेदानां यजुषां पाठः विहितः, अग्नायाहि वीतये इतः अहं सामानि गीतवान्, शन्नो देवीः इत्यादि मन्त्रैः अहम् अथर्वणान् मन्त्रान् पठितवान्। ओहो एवं वा, तर्हि वेदपाठात् प्राक् भवान् मङ्गलं कृतवान् वा?
तत् किं मङ्गलं नाम किम् अहं न जानामि। ओहो, तर्हि इदानीं मङ्गलं नाम किं, तस्य आचरणं नाम किं, तत्सर्वम् अहं वदामि। तत् सम्यक् अवगत्य मङ्गलाचरणपूर्वकं वेदाभ्यासं कुरु इति आदिष्टवान् जगद्गुरुः नारायणः। ततश्च अन्तर्हितः। तस्मिन् समये सः जगद्गुरुः श्रीमन्नारायणः ओम इति प्रणवस्य उच्चारणं करोति। ततश्च अथ अथ इत्यस्य शब्दस्य उच्चारणं करोति। अतः शास्त्रेषु प्रसिद्धमस्ति ओंकारश्च अथ शब्दश्च द्वावेतौ ब्रह्मणः पुरा कंठं भित्वा विनिर्यातौ तस्मात् मांगलिकौ उभौ। उभौ ओम अथ शब्दौ मांगलिकौ स्याताम् यतो हि जगद्गुरोः नारायणस्य कंठात् प्रप्रथमतया समुद्भूतौ इति कारणेन एतयोः शब्दयोः मंगलत्वम् अस्ति। मंगलाचरणपूर्वकम् एव वेदानाम् अभ्यासः कर्तव्यः। तदर्थमेव अस्माकं सदाचारे प्रायः सर्वकर्मणाम् आरंभे पुण्याहवाचनम् इति वयं कुर्मः। नाम अहः नाम दिवसः, अद्यतनदिवसः पुण्यकारकः इति वाचनं। कालः सर्वथा दोषरहितः न भवति। कालविषये वयं जानीमः, पञ्चाङ्गानि सन्ति, तिथिः, वारः, नक्षत्रं, योगः, करणम्। एतेषां सर्वेषां परस्परसहयोगेन अनेके योगाः उत्पद्यन्ते, अनेके गुणाः, अनेके दोषाः कालसम्बद्धाः भवन्ति। कालः यदि उत्तमः न स्यात् तर्हि तस्मिन् काले कृतं कार्यमपि विगुणं भवति। कार्यजातवैगुण्यनिवारणार्थं, कार्यजातस्य साद्गुण्यसम्पादनार्थम् अद्यतनदिवसे कालः अत्यन्तं पुण्यकारकः अस्ति। शुभं कार्यं समाचर इति विप्राः यदि आदिशन्ति तर्हि यतो हि वेदः वदति विप्रः नाम 28तमं नक्षत्रम्। अतः विप्रमुखात् यदि आगच्छति, अतः एव पुण्याः वाचने वयं शृणुमः पुण्याहं भवन्तो ब्रुवन्तु, अस्तु पुण्याहम् अथवा ओम पुण्याहम् इति प्रतिवचनं वदन्ति विप्राः। तस्मिन् पुण्याः वाचन संदर्भे एकं वाक्यं प्रसिद्धमस्ति, यत्र ओंकारस्य आदौ उच्चारणम् अनिवार्यमिति तस्य तात्पर्यम्। तद्वाक्यमेवमस्ति, यं कृत्वा सर्ववेदयज्ञक्रियाकरणकर्मारम्भाः शुभाः शोभनाः प्रवर्तन्ते तमहमोङ्कारमादिं कृत्वा ऋग्यजुस्सामाशीर्वचनं बहुऋषिसम्मतम्। बहुऋषिमतं संविज्ञातं भवद्भिरनुज्ञातः
पुण्यं पुण्याहं वाचयिष्ये वाच्यताम् इति प्रतिवचनम्। अत्र स्पष्टमस्ति यं कृत्वा नाम यम् ओङ्कारम् आदौ कृत्वा त्रयः अपि वेदाः अधीयन्ते तम् ओङ्कारम् आदौ कुर्वन्तः वयं वेदाध्ययनं कुर्मः। अतः एव वेदाध्ययनस्य आरम्भे अन्ते च अवश्यं प्रणवस्य उच्चारणं भवेदेव। तत्र वेदारम्भस्य समये वेदावसानस्य समये नाम आरम्भसमये अवसानसमये च कीदृशः प्रणवः उच्चारणीयः, सः कति मात्रात्मकः स्यात्, तस्य स्वरः कः स्यात् इत्यादि विषये गोपथब्राह्मणे छान्दोग्योपनिषदि एवं प्रातिशाख्यग्रन्थेषु च निर्देशाः सन्ति। अस्तु, एवं ओंकारपूर्वकं वेदपाठेन प्रजापतेः वेदपाठः सम्यक् सम्पन्नः, एकमपि पत्रं वृक्षात् न पतितं, सः सर्वोऽपि प्रजापतेः वेदपाठः एषः पलाशवृक्षः श्रुतवान्, अतः एषः पलाशः सुश्रवाः अस्ति। अतः अस्य सुश्रवसः पलाशवृक्षस्य अनुग्रहम् इच्छन् ब्रह्मचारी तस्य प्रदक्षिणां प्रणामं च करोति। एवं विशेषः। यथा वेदपाठस्य आरम्भे अन्ते च प्रणवस्य नाम ओंकारस्य वैशिष्ट्यमस्ति, प्राधान्यमस्ति, महत्त्वमस्ति, आवश्यकता वर्तते, तथा वेदभिन्नस्य ग्रन्थस्य काव्यस्य पुराणस्य नाटकस्य वा आरम्भे अथ शब्दस्य प्रयोगं पश्यामः। अथ शब्दः अपि प्रणव इव मङ्गलकारकः भवति। अत एव वयं यदि वैशेषिकाणि सूत्राणि पश्यामः, अथातो धर्मं व्याख्यास्यामः, अथ पदेन आरम्भः। यदि वयं व्याकरणशास्त्रं पठामः, तत्र महाभाष्यकारः पतञ्जलिः अपि अथ शब्दानुशासनम्, अथ योगानुशासनम्, महर्षिः जैमिनिः अपि अथातो धर्मजिज्ञासा एवं मीमांसाशास्त्रस्य प्रथमं। तथैव महर्षिः बादरायणः ब्रह्मसूत्राणामपि आरम्भे अथातो ब्रह्मजिज्ञासा एवं प्रकारेण अथ शब्दं वयं सर्वत्र पश्यामः। प्रणवस्य उच्चारः केवलं वेदाध्ययनस्य आरम्भे वेदाध्ययनस्य अवसाने, मन्त्राणाम् आरम्भे मन्त्राणाम् अवसाने एव विहितः भवति, न तु सर्वदा सर्वत्र सर्वैः। सर्वदा प्रणवस्य उच्चारणे केवलं सन्यासिनाम् एव अधिकारः, न तु गृहस्थानां सन्यासभिन्नानाम् एवं प्राचीना व्यवस्था परंपरा च। किंच तां परंपराम् अजानन्तः अथवा अश्रद्धधानाः अज्ञाः जनाः सर्वत्र प्रणवस्य उच्चारणं कुर्वन्तः पश्यामः। वस्तुतः तत् अयोग्यम् इति सदाचार अनुसंधान समये संदर्भे अस्माभिः सर्वैः अवश्यं ज्ञातव्यः अयम् अंशः प्रसंगवशात् अद्य मया प्रतिपादितः। अस्तु,
तर्हि अत्र आचार्यः महर्षिः लौगाक्षिः वदति यत् अग्निकार्यं सायं कर्तव्यं तच्च मेधाजननपर्यन्तम् उपनयनाग्नौ कर्तव्यं। नाम उपनयन प्रधान होम समये यः अग्निः स्थापितो भवति सः अग्निः मेधाजननपर्यन्तं रक्षणीयः। प्रतिनित्यं प्रातः सायं अग्निकार्यं नाम समिदाधानं तस्मिन्नेव अग्नौ ब्रह्मचारी कुर्यात्। मेधाजननानन्तरं सः अग्निः निवृत्तो भवति, शान्तो भवति। ततः परं लौकिकाग्नौ प्रतिनित्यम् अग्निकार्यं ब्रह्मचारी कुर्यात्। अत्र मनुस्मृतौ मनुवचनमपि एवं दृश्यते। मनुः वदति आमेधजननाद्रक्षेत् तम् औपनयनानलं तत्रैव सायं प्रातश्च शमिधं जुहुयादसौ। मेधाजननपर्यन्तम् उपनयनाग्निं रक्षेत् तस्मिन्नेव अग्नौ सायं प्रातः समिधं जुहुयात् ब्रह्मचारी। एवं प्रकारेण मनोः अभिप्रायः। सूत्राणां वृत्तिकारस्य अभिप्रायः एवमस्ति सर्वदा लौकिकाग्नौ एव अग्निकार्यम्। अग्निकार्यार्थं विशिष्टः अग्निः आवश्यकः नास्ति। लौकिकाग्नौ नित्यम् अग्निकार्यं भवितुमर्हति। एवमेव कारिकासु आदिष्टमस्ति अग्निकार्यञ्च भिक्षायाः प्राक् ऊर्ध्वं वा तदिष्यते पर्यूहणोक्षणे स्याताम् आदौ अन्ते च कर्मणः। तूष्णीं समिधमादध्यात् अग्नौ प्रादेशसंहिताम् एतयर्चाथवा दध्यात् अग्नये समिधन्त्विति स्पृष्ट्वाग्निं तेजसामेति त्रिस्सम्मार्ष्टि ततो मुखं प्रक्षाल्य हस्तम् अनलम् उपस्पृश्य अवमार्ष्टि च ओष्ठौ अलोमकौ कृत्वा संवृत्तौ तन्निमार्जनम् एवं त्रिरवमृज्याग्निम् उपस्थाय मयीत्यथ। एतासु कारिकासु कारिकाः इत्युक्तौ कुमारिलभट्टः यः भगवत्पूज्यपादानां जगद्गुरूणां शङ्कराचार्याणां पूर्वकाले वैदिकधर्मस्य यः पूर्वार्धः नाम कर्मकाण्डमार्गः तस्य मार्गस्य स्थापनम् अकरोत्। यस्य शिष्येषु प्रधानः मंडनमिश्रः यः अग्रे गत्वा शंकराचार्याणां प्रधानेषु चतुर्षु शिष्येषु अन्यतमः सुरेश्वराचार्यः यः शुक्लयजुर्वेदी यश्च शृंगेरी क्षेत्रे मठस्य प्रथमः आचार्यः इति संप्रदायविदः वदन्ति। ते कुमारिलभट्टाः मीमांसकाः महर्षेः जैमिनेः अत्यन्तं प्रियाः। ते यथा मीमांसासूत्राणां व्याख्यानानि कृतवन्तः तथैव भगवतः आश्वलायनस्य गृह्यसूत्रेषु वृत्तिः कारिकाञ्च रचितवान्। ततः इमानि वाक्यानि कुमारिलभट्टस्य। अस्तु, एतेषु वाक्येषु अग्निकार्यस्य सामान्यः विधिः वर्णितः। इदञ्च अग्निकार्यं
भिक्षायाः पूर्वं कर्तव्यं नाम भोजनात् प्राक् कर्तव्यं, भोजनानन्तरम् अग्निकार्यं न भवेत्। प्रातः भोजनात् पूर्वम् अग्निकार्यं भवेत्, तथैव रात्रिभोजनात् पूर्वम् अग्निकार्यं भवेत्। तत्र आदौ पर्यूहणं नाम परिसमूहनं पर्युक्षणं कृत्वा ततः समिदाधानं, समिधः आधानं स्थापनम्, अग्नौ समिधः स्थापनं, समित् समिधौ समिधः त्रिलिङ्गः एषः धकारान्तः शब्दः। समित् समिधौ समिधः, समित् आधानं समिदाधानं, समिधादानम् इति यद् वदन्ति तत् सर्वथा अनुचितम्। समित् आधानं समिदाधानम् एवं शब्दः। अस्तु, तच्च समित् आधानं तूष्णीं वा कुर्यात्। तूष्णीम् इत्युक्तौ अमन्त्रकं मौनेन, तूष्णीम् इत्यस्य अर्थः मौनेन। यदि मन्त्रः वक्तव्यः तर्हि एषः मन्त्रः तत्र वक्तव्यः। अग्नये समिधमाहार्षं बृहते जातवेदसे तया त्वमग्ने वर्धस्व समिधा ब्रह्मणा वयम्। इमं मन्त्रम् उक्त्वा अन्ते स्वाहा इति पदोच्चारण समये हस्ते विद्यमानां समिधम् अग्नौ समर्पयति माणवकः। तन्नाम समिदाधानम्। समित् होमानन्तरं यदा सा समित् सम्यक् प्रज्वलति ततः परं हस्तौ उपस्पृश्य नाम अप उपस्पृश्य जलेन हस्तस्पर्शं कृत्वा, जलस्य हस्तस्पर्शं कृत्वा पुनः अग्नौ हस्तौ प्रतितप्य तयोः हस्तयोः मुखमार्जनं करोति, मुखसम्मार्जनं करोति माणवकः। तेजसामा समनज्मि, तत्र एषः मन्त्रः। तत्रैव निमार्जनं कर्तव्यं। निमार्जनं नाम ओष्ठौ अलोमकौ कृत्वा, ओष्ठौ अलोमकौ कृत्वा तन्नाम निमार्जनम्। एवं प्रकारेण अनन्तरम् उपस्थानम्। उपस्थाने मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु इत्यादि षण्मन्त्राः प्रसिद्धाः। मयि मेधां मयि प्रजां मयि अग्निस्तेजो दधातु प्रथमः मन्त्रः। मयि मेधां मयि प्रजां मयि इन्द्रियं दधातु द्वितीयः मन्त्रः। मयि मेधां मयि प्रजां मयि सूर्यो भ्राजो दधातु तृतीयः मन्त्रः। ततः परं यत्ते अग्ने तेजस्तेनाहं तेजस्वी भूयासं चतुर्थः। यत्ते अग्ने हरस्तेनाहं हरस्वी भूयासं पंचमः। यत्ते अग्ने वर्चस्तेनाहं वर्चस्वी भूयासम् इति षष्ठः। एवं षड्भिः मन्त्रैः अग्निम् उपस्थाय तदनन्तरम् अग्निं प्रणमेत्, अन्ते विभूतिं धारयेत्। एवं प्रकारेण अग्निकार्यम्। अत्र अग्निकार्यविधिं सर्वम् उक्त्वा अग्रे वदन्ति अग्निकार्यान्ते ब्रह्मचारी ततोऽभिवादयेद् वृद्धान् अग्निकार्यात् अनन्तरं। प्रातः सायञ्च ब्रह्मचारी अग्निकार्यानुष्ठानानन्तरम् अवश्यं वृद्धानाम् अभिवादनं कुर्यात्। अभिवादनविषयः पूर्वम् अस्माभिः चिन्तितः, अतः तस्य विस्तारः इदानीं न करोमि। तत्र कश्चन विशेषः अत्र दर्शयन्ति, अंशं मात्रं तत् स्पृष्ट्वा अग्रे गच्छामः। श्राद्धं व्रतं तथा दानं देवताभ्यर्चनं तथा यज्ञञ्च तर्पणं
चैव कुर्वन्तं नाभिवादयेत्। ब्रह्मचारी यम् अभिवादयते सः वृद्धः यदि श्राद्धे निमग्नः, यदि सः व्रतम् आचरति, यदि सः दानकर्मणि युक्तः, यदि सः देवताभ्यर्चने संलग्नः, यज्ञे उपविष्टः, यदि सः तर्पणं कुर्वन् अस्ति, तर्हि एतेषु समयेषु अभिवादनं न कर्तव्यम्। यतोहि एतेषु समयेषु सः आचार्यः, गुरुः, वृद्धः, ज्ञानवृद्धः, वयोवृद्धः, ज्येष्ठः मौनेन तिष्ठेत्, किम् एकमनाः भवेत् इति शास्त्रस्य आदेशः। इति कारणेन तस्मिन् समये यदि ब्रह्मचारी अभिवादनार्थं गच्छति तर्हि तस्य व्रतभङ्गः, नियमलोपः भवति। तथा न कर्तव्यम्। अतः यावत्पर्यन्तं वृद्धस्य आरब्धं कार्यं न समाप्यते तावत्पर्यन्तं स्थित्वा प्रतीक्ष्य यदा सः मुक्तः भवति ततः परं प्रश्नपूर्वकमेव अभिवादनं कर्तव्यम्। भगवन् इदानीम् अहम् अभिवादनं करोमि वा? यदि सः अनुमन्यते तर्हि अभिवादनं कर्तव्यम्। एवं प्रकारेण अभिवादने अस्ति कश्चन विशेषः। अन्यच्च यः प्रत्यभिवादनं जानाति तस्मै एव अभिवादन विधानेन नमस्कारः कर्तव्यः। यः प्रत्यभिवादनं न जानाति तस्मै सामान्य नमस्कारः एव कर्तव्यः। अभिवादनम् इत्युक्तौ अस्माकं देशे प्रसिद्धमस्ति, यत्र गोत्रप्रवर शाखा सूत्रोच्चारणपूर्वकं स्वन्नाम उक्त्वा भवन्तम् अभिवादये इति कथनपूर्वकं सः ब्रह्मचारी गुरून् प्रणमति। प्रणमति वा प्रणमते? नमति नमता भवति। प्रणमति प्रणमति भवति वा? अस्तु, एकपदी। तस्य प्रसिद्धं वाक्यम् एवम् अस्ति, चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु, आङ्गिरसभार्हस्पत्य भारद्वाजेति त्र्यार्षय प्रवरान्वित भारद्वाजगोत्रः। आपस्तम्भसूत्रः कृष्णयजुर्वेदस्य तैत्तिरीयशाखाध्यायी गोविन्दशर्मा अहं भो गुरो अभिवादये। प्रायः सर्वत्र अहं शृणोमि श्रीकृष्णयजुशाखाध्यायी इति वदन्ति। किञ्च इदं कथनं किञ्चित् अयोग्यमिति भाति। यतोहि कृष्णयजुः इति शाखा नाम नास्ति, इति वेदस्य नाम अस्ति। अतः शाखायाः उच्चारणं कर्तव्यं तर्हि तैत्तिरीयशाखाध्यायी वक्तव्यम्, अथवा कृष्णयजुर्वेदाध्यायी इति वक्तव्यं। किञ्च कृष्णयजुशाखाध्यायी इति कथं वदन्ति इति नाहं जाने। ये श्रोतारः अत्र विज्ञाः अनुभवसम्पन्नाः ज्येष्ठाः ते कृपया अस्मिन् विषये चिन्तनं कुर्युः। यदि शक्यते तर्हि अत्र किं वदामः, तस्य समीक्षां कृत्वा पुनः सम्यग् रीत्या तस्य उच्चारणं कुर्युः। अस्तु।
एवं प्रकारेण अभिवादनस्य धर्मविषये अत्रैव अन्यः कश्चन धर्मः वदति। बृहन्नारदीयपुराणे वचनं सभायां यज्ञशालायां देवतायतनेष्वपि प्रत्येकन्तु नमस्कारः अन्तिपुण्यं पुरा कृतम्। सभा जायमाना अस्ति, सभासु नैके ज्येष्ठाः वृद्धाः आचार्याः उपविष्टाः, तथैव यज्ञः प्रवर्तते, यज्ञशालायां नैके ऋत्विजः तपस्विनः वेदविद्वांसः उपविष्टाः, तथैव देवमन्दिरेषु उत्सवादि सन्दर्भेषु अनेके ज्येष्ठाः उपविष्टाः भवन्ति। एतेषु सन्दर्भेषु विभज्य विभज्य नमस्कारः न कर्तव्यः, विभज्य अभिवादनं न कर्तव्यम्। यदि तत्र चत्वारः आचार्याः तर्हि चत्वारः नमस्काराः पार्थक्येन तत्र न भवेयुः इति अस्य वचनस्य स्पष्टार्थः। यदि तथा करोति तर्हि पुरा कृतं पुण्यं हन्ति, सः पुण्यहीनः भवति, तस्य पुण्यं नश्यति। तर्हि किं कर्तव्यं? सभायाम् एकः एव नमस्कारः, सभाम् उद्दिश्य नमस्कारः। सभासु यावन्तः उपविष्टाः सन्ति सभासदाः तान् सर्वान् उद्दिश्य नमः सभाभ्यः सभापतिभ्यश्च इति, यतो हि यजुर्वेदः एव अस्मान् उपदिशति, अतः सभायाम् एकः एव नमस्कारः। तथैव यज्ञशालायां, तथैव उत्सवेषु तात्पर्यं यत्र अनेके विद्वांसः अनेके आचार्याः एकत्र उपविष्टाः भवन्ति तदानीं पार्थक्येन प्रत्येकस्य भिन्नः भिन्नः नमस्कारः न कर्तव्यः, अपि तु सर्वेषां कृते एकः एव नमस्कारः भवेत् इति अस्य तात्पर्यम्। एवं यदा ब्रह्मचारी सन्ध्यावन्दनात् परम् अग्निकार्यं समाप्य अभिवादनपूर्वकं वृद्धान् प्रणमति, ततः प्रत्यभिवादनेन आशिषः प्राप्नोति, ततः परम् एव सः सायंकालीन रात्रिभोजनं कुर्यात्। तदेव महर्षिः याज्ञवल्क्यः वदति, कृताग्निकार्यो भुञ्जीत वाग्यतः गुरुवनुज्ञया। गुरूणाम् आज्ञां स्वीकृत्य अग्निकार्यानन्तरम् एव नियमपूर्वकं, नाम वाङ्नियमपूर्वकं, नाम मौनेन ब्रह्मचारी भोजनं कुर्यात्। अस्तु, एतावत्पर्यन्तम् अद्य अस्माकं सदाचारस्वरूपकथन अंगत्वेन सायंकालीन संध्यावन्दनोत्तरं कर्तव्यानाम् आचाराणां विषये चिन्तनं वयं कृतवन्तः। इदानीम् इतोपि एकम् अंशम् उक्त्वा अहं विरमामि। धर्मानुष्ठान विषये चिन्तनं कथं स्यात् इति मनुस्मृतेः द्वितीयाध्यायस्य आरम्भतः बोधितमस्ति।
तत्र तृतीयः श्लोकः एवमस्ति संकल्पमूलः कामो वै यज्ञाः संकल्पसंभवाः व्रतानि यमधर्माश्च सर्वे संकल्पजा स्मृताः। सर्वः अपि कामः संकल्पमूलः भवति। न केवलं कामस्य मूलं संकल्पः भवति अपितु सर्वे यज्ञाः अपि संकल्पात् एव उद्भवन्ति, जायन्ते, अनुष्ठीयन्ते च। तथैव सर्वेषां व्रतानां, सर्वेषां यमानां, सर्वेषां नियमानां मूले अपि संकल्पः भवति। एतावदेव किं सर्वे संकल्पजा स्मृताः। सर्वमपि कार्यजातं संकल्पात् एव जायते। यथा भगवतः निर्मितायाः अस्याः सृष्टेः पूर्वं भगवान् अपि संकल्पं कृत्वा संकल्पानुसारेण एव सृष्टेः निर्माणम् अकरोत्। स च भगवतः संकल्पः तैत्तिरीयोपनिषदि एवं श्रूयते। एकोऽहं बहुस्यां प्रजायेयम्। एषः भगवत्संकल्पः एव सर्वस्याः अपि सृष्टेः मूलकारणम् इति शास्त्रेषु प्रतिपादितमस्ति। अस्तु, एवं प्रकारेण यद्यपि कामात्मता प्रशस्ता नास्ति, अकामता न इह प्रशस्ता, वेदाधिगमः काम्यः एव भवति, कर्मयोगः यः वैदिकः सः अपि काम्यः एव अस्ति। किञ्च एतेषां काम्यानाम् अथवा धर्माणां सर्वेषाम् अपि मूले संकल्पः भवति। यतो हि संकल्पमूलाः एव सर्वे धर्माः, संकल्पमूलानि एव सर्वाणि कार्याणि कर्माणि। अतः संकल्पः मनसः सृष्टिः। अतः संकल्पपूर्वकं सर्वाणि कर्माणि वयं कुर्मः। एषः विशेषः अस्मिन् संदर्भे विज्ञाप्य अहम् इदानीं पुनः एकवारं श्रोतृभ्यः उपस्थितेभ्यः सर्वेभ्यः प्रणामाञ्जलिं धन्यवादाञ्च समर्प्य कृपया सर्वे प्रयत्नं कुर्वन्तु संस्कृतं वक्तुं, संस्कृतं पठितुं, संस्कृतं श्रोतुं। संस्कृतं सरलं, संस्कृतं मधुरं, संस्कृतं मम अस्माकम् इति सर्वे मनसि कृत्वा संस्कृतं सर्वेषां, संस्कृतं सर्वत्र अस्य ध्येयस्य पूर्तये प्रयत्नरताः भवेयुः इति सर्वान् सम्प्रार्थ्य अहं विरमामि। ओम तत्सत्। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। धन्यवादाः। जयतु भारतं, जयतु संस्कृतं। कृपया एकैकः अपि अग्रे आगत्य यदि प्रश्नाः सन्ति चेत् पृच्छतु। किमपि वक्तव्यमस्ति चेत् अवश्यं वदन्तु। संस्कृतसम्भाषणं सर्वे कुर्वन्तु इति विज्ञाप्य अहम् इदानीं तिष्ठामि।
धन्यवाद सहस्राणि महोदय। भवतः ज्ञानदानम् अत्यंत योगदायकं लाभदायकं च अस्ति। अस्तु, आगच्छन्तु। यथा अस्माकं गुरुः सूचितवान् तथैव कृपया किमपि प्रश्नः अस्ति वा, सन्देहः अस्ति वा, अनुमानम् अस्ति वा, प्रश्नः अस्ति वा, कृपया आगत्य पृच्छन्तु। नो चेत् अग्रे गत्वा संस्कृत पठन विषये, संस्कृत संभाषण विषये यावत् अहं जानामि तावत् अहं वक्तुं प्रयत्नं करोमि। कोऽपि वक्तुम् इच्छन्ति चेत् कृपया अन्म्यूट् करोतु। अस्तु, वी.एस्. लक्ष्मी महोदये। नमो नमः। किं नमो। गृहस्थः प्रणव समेत हरिः नमः शिवाय इति वक्तुं सम्यक् अस्ति वा? महोदय, प्रश्नः किमस्ति? हरिः ओम् इति वा? ओम समेत हरिः अथवा नमः शिवाय इति वक्तुं अस्तु, सम्यक् अस्ति वा? अहं प्रार्थयामि अस्माकं गुरुमहोदयं काप्रेवर्यं समाधानं दानाय। महोदय, अत्र ओम हरिः ओम नमः शिवाय किम् उत्तमम् इति? गृहस्थ कर्तुं अस्तु हरि ओम वदन्तु। महोदय, वदन्तु। महोदय कृपया हरि ओम। वदन्तु महोदय। लक्ष्मी गृहस्थः प्रणव किं समेत हरिः अथवा नमः शिवाय इति वक्तुं सम्यक् अस्ति वा? मया पुनः एकवारं मया न श्रुतं, कृपया। हरि ओम। नमो नमः महोदय। नमस्ते नमस्ते भगिनी, वदतु वदतु। भवान् उक्तवान् गृहस्थ ओम ओम ओम। गृहस्थ प्रणव समेत नमः शिवाय अथवा भगवते वासुदेव इति सम्यक् अस्ति वा वक्तुम्? अस्तु अस्तु। जपं कर्तुं मया किञ्चित् अवगतं भवत्याः प्रश्नस्य तात्पर्यं। तत्र यदि सद्गुरुः तथा उपदिशति तर्हि तथा वक्तव्यं। सद्गुरूणाम् उपदेशाभावे प्रणवस्य उच्चारः अयोग्यः एव इति पूर्वाचार्याणां सदाचारः, अभिप्रायः, आदेशश्च। तत्र पुनश्च पञ्चाक्षरोऽयं मन्त्रः इति वयं वदामः। पञ्चाक्षरं पावनमुच्चरन्तः इति शङ्कराचार्याणाम् अपि कथनं। तर्हि नमः शिवाय एतावता पञ्च अक्षराणि समाप्तानि। नकारः प्रथमः, मकारः द्वितीयः, ष्टिकारः तृतीयः, वाकारः चतुर्थः, यकारः पञ्चमः। तदनु भगवत्पूज्यपादाः शङ्कराचार्याः नागेन्द्रहाराय इत्यादि स्तोत्रमपि रचितवन्तः। तर्हि
पंचाक्षराणि एव उच्चारणीयानि पंचाक्षरस्य मंत्रस्य जपं वयं कुर्मः इत्येव खलु। यदि तत्र प्रणवः युज्यते उपयुज्यते तर्हि तस्य षडक्षरत्वं भवेत् मन्त्रस्य। तर्हि भवन्तः षडक्षरं मन्त्रम् इच्छन्ति वा पञ्चाक्षरं जपन्ति वा एतदपि चिन्तनीयम्। यदि गुरुः षडक्षरं मन्त्रम् उपदिशति तर्हि षडक्षरं पठन्तु, यदि पञ्चाक्षरम् उपदिशन्ति तर्हि पञ्चाक्षरं पठन्तु इति तात्पर्यम्। अवगतं वा? आं महोदय, हरि ओम्। धन्यवादः। हरि ओम्, धन्यवादः। अस्तु अस्तु। अग्रे। कृपया आगच्छन्तु। संस्कृतमाध्यमे कानिचन वाक्यानि वदन्तु। स्वपरिचयं वा, स्वग्रामस्य विषये वा, स्वदिनचर्यविषये वा किमपि स्वीकरोतु, स्वीकृत्य वक्तुं प्रयत्नं करोतु। भूमिक् महोदय वदति वा किमपि वाक्यानि वक्तुं शक्नोति वा? वैष्णवी महोदय। हरि ओम्। आम्। पंकज महोदय। सर्वे नमो नमः। आम्, मम नाम पंकजः। अहं मध्यप्रदेश सीहोर जिलातः अस्मि। मम गुरुकुल वैदिकविद्यापीठं नर्मदायाः दक्षिणतटे दक्षिणतीरे तत्र इति गुरुवर्येण उक्तं तदेव। तत्र चतुर्षु वेदेषु चतुर्णां वेदानां सप्तशाखानाम् अध्ययनं प्रचलति। ऋग्वेदस्य शाकलशाखा, यजुर्वेदस्य कृष्णयजुर्वेदस्य शुक्लयजुर्वेदस्य माध्यन्दिनी शाखा एवं काण्वशाखा, एवं च शुक्लयजुर्वेदस्य एवं कृष्णयजुर्वेदस्य तैत्तिरीयशाखा, अथर्ववेदस्य पैप्लारशाखा, शौनकशाखा इति, एवं सामवेदस्य कौथुमशाखा। एतावत् चतुर्णां वेदानाम् अध्ययनम्। एवं च आवासीय गुरुकुलं प्रातः 4 रात्रौ 10 पर्यन्तं तत्र छात्राणां दिनचर्या अस्ति। तत्र संस्कृत विद्यालयः एवं वेद विद्यालयः द्वौ विद्यालयौ स्तः। संस्कृत विद्यालयः महर्षि पतंजलि संस्कृत वेद विद्या संस्कृत माध्यमेन, एवं च वेद विद्यालयः राष्ट्रीय वेद विद्या प्रतिष्ठान तत्र मानितः। एवं च तत्र इदानीं वर्तमान समये नव प्रवेशार्थ न गतवर्षे 250,100 एतावन्तः छात्राः आसन्। इदानीं तत्र इतोपि संगीतम्, अन्यत् धनुर्वेदम्, आयुर्वेदं, योगः, योगचिकित्सा केन्द्रम् इति सर्वं
प्रचलितमस्ति। तत्र अस्माकं लक्ष्यमेव पुरातनानां ग्रन्थानाम् अध्ययनम्, अध्यापनं, संरक्षणं च। अयं गुरुकुलः तत्र सर्वं तत्रैव आचार्याः निवसन्ति, गुरुछात्राः तत्रैव इति। तत्र विद्यालयः कक्षा प्रथमवर्ष कक्षा षष्ठीतः कक्षा द्वादशी पूर्वमध्यम उत्तरवर्षपर्यन्तम् अस्ति। अहं तत्रत्येव छात्रः अस्मि। पूर्वे तत्रैव पठितम्। अहं कक्षा षष्ठीतः द्वादशपर्यन्तं तत्रैव पठितम्। इदानीं तत्र आचार्यः इति मम दायित्वं। व्याकरणम्, अन्यत् स्तोत्राणां संस्कृतसम्भाषणं च इति पाठयन् अस्मि। नमो नमः। अग्रे इतोपि यदा समयः गुरुणा मिलिष्यति तदा इतोपि अग्रिम समये इतोपि वदिष्यामि अन्यतमः विषयः स्वीकृत्य। इदानीं मम गुरुकुलस्य परिचयः इति यावत् एव। नमो नमः। सर्वान् प्रणमामि। अस्तु, धन्यवादः महोदय। कृपया प्रति सप्ताहे तत्र प्रविशन्तु, आगत्य आमाम्, अवश्यमेव अवश्यमेव। तत्र तु सर्वे संस्कृत पठितारः एव, विद्यार्थिनः एव। आमाम्, अवश्यमेव अतः कृपया अवश्यमेव। तत्र किञ्चित् किञ्चित् सरल संस्कृतमाध्यमे आमामामाम्, वदन्तु। अवश्यमेव अहं प्रयत्नं करिष्यामि पाठितुं आम्, सर्वान्। अस्तु अवश्यमेव। अस्तु अस्तु महोदय, अस्तु। नमो धन्यवादः, नमः। नमस्कारः। अस्तु, अन्य कोऽपि? हरि ओम् महोदय, नमस्कारः महोदय। वैष्णवी महोदय वदन्तु। आं महोदय, नमस्कारः। नमस्कारः। आं महोदय। महोदय, श्वः वृष्टिः भवेत् इति अहं मन्ये, किन्तु मेघः निशा इव भवेत् इदानीं। तदैव महोदय, वातावरणम् अपि किञ्चित् शीतलं भवेत् इति अहं मन्ये महोदय। आतपात् किञ्चित् समीचीनम् अस्ति, वृष्टिः भविष्यति चेत् इति सर्वे अपि जानीमः महोदय। सत्यं सत्यं महोदय, एवं महोदय, अन्यं विषयम् अहं न जानामि। धन्यवादः। अस्तु, धन्यवादः। एवमेव किमपि वाक्यद्वयं वा वाक्यत्रयं वा ये किञ्चित् जानन्ति किञ्चित् एव वदन्तु। अत्र संस्कृतसत्रम् इति खलु, अतः किञ्चित् संस्कृतमाध्यमे वदेयुः इति प्रार्थना। आं महोदय, धन्यवादः। भूमिक महोदय, मम नाम इत्यादि वक्तुं शक्नोति वा? न महोदय। आम्, अस्तु। अस्तु अस्तु, धन्यवादः। अस्तु, अहं तु 10 निमेषपर्यन्तं यथा अहं सुलभतया संस्कृतमाध्यमेन कथं सम्भाषणं कर्तुं शक्नुमः इति गतसप्ताहे उक्तवान्। तथैव तत् विषयमेव पुनरेकवारं स्मरणं कारयामि। आगच्छन्तु, पुनरेकवारं स्मरणं कुर्मः। नूतनजनानां प्रति लाभं भवति, पुरातनजनानां प्रति अपि लाभं भवति इति अहं मन्ये। अतः एव पुनरेकवारम् अहं तत्र
समर्पितुं प्रयत्नं करोमि। अस्तु, आगच्छन्तु। अत्र स्लैड् अस्ति, विशेषक्रियापदानि इति अत्र अस्ति। विशेषक्रियापदानि, अत्र विशेषं किम् इति पश्यामः। अत्र गतसप्ताहे अहम् उक्तवान्, पश्यन्तु, करोति करोमि इति तेलुगु माध्यमे करोति करोमि इति अस्ति। చేస్తాడు చేస్తాను, करोति करोमि इति अत्र एतत् पदस्य उपयोगं कृत्वा तेलुगुजनाः सम्यक् रूपेण वाक्यनिर्माणं कर्तुं शक्नुवन्ति। कथम् इति एकवारं पुनः वदामि। अत्र तेलुगुमाध्यमे स्नानम् इति पदम् अस्ति। स्नानं చేస్తాను, చేస్తాను इति पदस्य स्थाने करोमि, स्नानं करोमि। अहं तु वयं जानीमः, अहं स्नानं करोमि, अहं दन्तधावनं करोमि, अहं प्रयाणं करोमि, अहम् आह्वानं करोमि इत्यादि प्रयाणम्, आह्वानं, स्नानं, दन्तधावनं, संध्यावन्दनं, व्यायामम् इत्यादि तेलुगुपदानि सर्वे अपि माध्यमतः एव तेलुगुमाध्यमे आगतानि। तानि पदानि उपयोगं कृत्वा सम्यक्तया संस्कृतवाक्यनिर्माणं वयं कर्तुं शक्नुमः। अतः तत्र अहं प्रयाणं करोमि, अहं कर्पूरनीराजनं ददामि, अहं संध्यावन्दनं करोमि, अहं व्यायामं करोमि, अहं योगाभ्यासं करोमि, अहम् आह्वानं करोमि इत्यादि बहवः वाक्यानि निर्माणं कर्तुं शक्नुमः। एतानि सर्वाणि वाक्यानि शुद्धानि एव। अस्तु, अनन्तरं बहुवचनं पश्यामः चेत् कुर्वन्ति। अत्र करोति, वेङ्कटेश्वर देवस्य दर्शनं करोति, वेङ्कटेश्वर दर्शनं करोति। एकः एव अत्र बालकः वेङ्कटेश्वर दर्शनं करोति, महिला वेङ्कटेश्वर दर्शनं करोति, कुटुम्बं वेङ्कटेश्वर दर्शनं करोति, परिवारं वेङ्कटेश्वर दर्शनं करोति इति एकवचनवाक्यं भवति। बहुवचनम् अत्र बालकाः वेङ्कटेश्वर दर्शनं कुर्वन्ति इति बहुवचनम्। अस्तु, अत्र करोमि इति एकवचनं, वेङ्कटेश्वर दर्शनं करोमि, अहं दर्शनं करोमि इति एकवचनं भवति। अत्र कुर्मः इति वयं वेङ्कटेश्वर दर्शनं कुर्मः, अहम् इति एकवचनं, वयम् इति बहुवचनं। तदनन्तरं भविष्यत्कालः, करिष्यति, करिष्यामि। अत्र पश्यन्तु, नरेन्द्र मोदी महोदयः भारतराज्यस्य पालनं करोति। भविष्यत्कालं नरेन्द्र मोदी महोदयः भारतराज्यस्य परिपालनं करिष्यति। अत्र आगामि मासे अपि, आगामि वर्षे अपि इति भविष्यत्कालः करिष्यति इति। एवमेव करिष्यामि, अहं संस्कृतसम्भाषणं करोमि, सम्भाषणं करोमि। भविष्यत्कालम् अहं संस्कृतसम्भाषणं करिष्यामि इति। भविष्यत्काले अपि अहं सम्भाषणं करिष्यामि इति। अस्तु, अद्य रामायणपठनं करोमि,
రామాయణ పఠనం కరోమి, రామాయణ పారాయణం కరోమి, లక్ష్మీ సహస్రనామ పారాయణం కరోమి इति अद्य। अनन्तरं भविष्यत्काले अपि लक्ष्मी सहस्रनाम पारायणं करिष्यामि। भविष्यत्काले वयं जानीमः भविष्यत्कालम् इत्युक्ते अद्य रविवासरः, सोमवासरं भविष्यत्कालः, मङ्गलवासरं भविष्यत्कालः, एवमेव आगामि 2025 वर्षः अपि भविष्यत्कालः इत्यादि। करिष्यति, करिष्यामि, सम्भाषणं करोमि, सम्भाषणं करिष्यामि। अत्र बहुवचनं करिष्यन्ति, करिष्यामः इति बहुवचनं भवति। अस्तु, भूतकालं। भूतकालम् इत्युक्ते अद्य रविवासरः, शनिवासरः भूतकालमस्ति, शुक्रवासरः भूतकालमस्ति, गुरुवासरः भूतकालमस्ति, 2023 भूतकालमस्ति। अस्तु, अहं रामायणपठनं करोमि, अत्र अद्य करोमि इति। करिष्यामि, भागवतपठनं करिष्यामि, आगामि संवत्सरे 2025 वत्सरे महाभारतस्य पठनं करिष्यामि। किन्तु 2023 भूतकालं, भूतकाले अहं भागवतस्य पोतनमहोदयस्य भागवतस्य पठनं कृतवान् इति भूतकालं। स्त्रीलिङ्गे कृतवती इति, कृतवन्तः, कृतवत्यः इति भूतकालम्। अत्र कृतवन्तः, अहं कृतवान्, बालकः कृतवान्, बालकः 2023 वर्षे नवमकक्षायां पठनं कृतवन्तः, कृतवान्। बालकाः 2023 वर्षे नवमकक्षायां पठनं कृतवन्तः इति भूतकालमस्ति। एवमेव कृपया अभ्यासं कर्तुं प्रयत्नं करोतु। अत्र कष्टं तु किमपि नास्ति। दिनचर्या भवन्तः स्वीकुर्वन्ति चेत् स्नानं करोमि, दन्तधावनं करोमि, अल्पाहारं करोमि, प्रयाणं करोमि, विद्याभ्यासं करोमि, पुनस्मरणं करोमि, अध्ययनं करोमि, सन्ध्यावन्दनं करोमि इति सुलभमस्ति। अत्र अहं योजयतु, अहम् अध्यापनं करोमि, अहं सन्ध्यावन्दनं करोमि, अहं व्यायामं करोमि इति सुलभतया वक्तुं शक्नुमः। एवमेव भविष्यत्कालः, एवमेव भूतकालः। अस्तु, दर्शनं कृतवान्, दर्शनं करिष्यामि, दर्शनं करोमि इति एव। प्रार्थनां करोमि, प्रार्थनां करिष्यामि, प्रार्थनां कृतवान् इति। अस्तु, धन्यवादः। अहं अत्र समापनं करोमि। किमपि उत्साहः अस्ति चेत् कृपया आगच्छन्तु। एतानि पदानि करोति, करोमि, करिष्यति, करिष्यामि, कृतवान्, कृतवती उपयोगं कृत्वा वाक्यं वक्तुं प्रयत्नं करोतु। మీకు అర్థమైనట్లయితే గనక వాక్యాలు చెప్పే ప్రయత్నం చేయండి దయించి। శారదా మహోదయ। नमस्ते महोदये। महोदय नमस्कारः। नमस्कारः। मम नाम शारदा। वयं संस्कृत अध्ययनं कुर्मः उत्तमं वा? आम्, सम्यक् महोदय। एतदस्ति वर्तमानकालः। एतत् वाक्यमस्ति वर्तमानकालः। अद्य कुर्मः इति। आम्, भविष्यत्कालम् अहं
करिष्यति करिष्यामि अहं पूजां करिष्यामि उत्तमं पूजां करिष्यामि उत्तमं पूजां करिष्यामि धन्यवादः महोदय भूतकालं भूतकालं करिष्यति करिष्यामि कृतवती इति भूतकालम् अस्तु अत्र रिकार्डिङ्ग् तु अस्ति एव तदनन्तरं कक्षायाः अनन्तरमपि भवती यूट्यूब् मध्ये दर्शितुं शक्नुवन्ति महोदय धन्यवादः महोदय धन्यवादः वैष्णवी महोदय आं महोदय बालकः स्नानं करोति बालकाः स्नानं कुर्वन्ति उत्तमं बालिका पठनं करोति बालिकाः पठनं कुर्वन्ति तदनन्तरं करोति कृतवान् वृद्धः जपं कृतवान् अत्र भूतकालं खलु भूतकालपदं किमपि उपयोगं करोतु अद्य इति रविवासरः अद्य इति भूतकालं अहं महोदय 2023 संवत्सरे परिचय कक्षा कृतवती उत्तमं परीक्षा लिखितवती तदनन्तरं कृतवती उत्तमं कृतवती अहं 2024 आगस्ट् मासे शिक्षा परीक्षा लेखिष्यामि लेखनं करिष्यामि महोदय करिष्यामि लेखनं करिष्यामि इति उत्तमम् अस्ति लेखनं करिष्यामि महोदय तदनन्तरं लेखिष्यामि अपि साधु किन्तु लेखनं करिष्यामि अत्र करोति करोमि इति पदानाम् उपयोगं खलु वयम् अत्र पठनं महोदय अतः एव अहं लेखनं करिष्यामि महोदय तदनन्तरं महोदय करिष्यामि कृतवान् अहं वयं संस्कृतभाषणं करिष्यामः वयं संस्कृतेन सम्भाषणं करिष्यामः चेत् संस्कृतमाध्यमे सम्भाषणं करिष्यामः महोदय तदपि उत्तमम् वयं तदनन्तरं बालिका पुत्रः अद्य संस्कृतं पठति अद्य खलु अतः यः संस्कृतपाठं कृतवान् यः इत्युक्ते यस्टर्डे महोदय कृतवान् भूतकालं तदन् स्वः बालकः पाठशालां स्वः बालकः श्लोकपठनं करिष्यति उत्तमम् करोति कुर्वन्तु करिष्यति कृतवान् जनकः गृहकार्यं यः कृतवान् नो चेत् मङ्गलवासरे कृतवान् भूतकालं खलु भूतकालं महोदय माता यः ओदनपाकं कृतवती स्वः माता बिस्मिल्लाबात् करिष्यति अस्तु जनकः स्वः गृहकार्यं करिष्यति वा महोदय
श्वः खलु स्वः श्वः करिष्यति भविष्यत्कालं श्वः इति भविष्यत्कालं पितराः स्वः स्वः प्रयाणं कृतवन्तः न न न न न यः खलु यः कृतवन्तः इति भूतकालं खलु यः पिता पितरौ पितरः यः तिरुपति नगरं प्रयाणं कृतवन्तः उत्तमं सम्यक् एव धन्यवादः महोदय अस्तु धन्यवादः अस्तु अन्ये जनाः कोऽपि एवं वक्तुम् इच्छन्ति चेत् कृपया आगच्छन्तु ఇక్కడ తెలిసిన వాళ్ళు ఉన్నారు కొత్తగా నేర్చుకుంటున్న వాళ్ళు ఉన్నారు దయించి ఇది మంచి అవకాశం మీకు నేర్చుకునే దానికి అందుకని తప్పనిసరిగా రండి ప్రయత్నం చేయండి ప్రయత్నం చేయడంలో తప్పేం లేదు అస్తు ఇంకా ఎవరైనా ఉన్నారా అస్తు ధన్యవాదः समापनं कुर्मः स्वस्ति कुर्मः ॐ स्वस्ति प्रजाभ्यः परिपालयन्तां न्यायेन मार्गेण महीं महिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशोऽयं क्षोभरहितः ब्राह्मणाः सन्तु निर्भयाः अपुत्राः पुत्रिणः सन्तु पौत्रिणः अधनाः सधनाः सन्तु जीवन्तु शरदां शतम् सत्यं वद धर्मं चर स्वाध्यायान् मा प्रमदः पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः अस्तु इदानीं जातीयगीतं जनगणमन इति गायामि कृपया उत्तिष्ठन्तु जनगण मन अधिनायक जय हे भारत भाग्य विधाता पंजाब सिंधु गुजरात मराठा द्राविड उत्कल वंगा विंध्य हिमाचल यमुना गंगा उच्चल जलधि तरंगा तव शुभ नामे जागे तव शुभ आशीष मागे गाहे तव जय गाथा जन गण मंगलदायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे जय हिंद धन्यवादः जय हिंद महोदय धन्यवादः पुनर्मिलामः धन्यवादः महोदय महोदय एतानि श्लोकानि कृपया गणे स्थापयतु महोदय म्यूट् मध्ये अस्ति महोदय भवान् आम् अवश्यं स्थापयामि
धन्यवादः महोदय। नमस्कारः। हाँ।